रमणं लक्ष्म्याः पूर्णबोधान् गुरूनपि व्याख्यां तत्त्वविवेकस्य करिष्यामो यथामति। इदानीम् अग्रे अभावस्य निरूपणं क्रियते, अभावस्य विभागः क्रियते। तत्र आदौ टीकाकृत्पादाः वदन्ति तत्र भावनिरूपणस्य बहुत्वात् पश्चादुद्दिष्टस्यापि अभावस्य प्रभेदम् आदौ आह। वस्तुतः तत्र पूर्वस्मिन् श्लोके द्विविधं परतन्त्रं च भावो भाव इति रीतः इति परतन्त्रं द्विविधं वर्तते। तत्र भावः इति ईरितः पदार्थः भावः, अभावः इति ईरितः पदार्थः अभावः इति तत्र भावस्य प्रथमं तत्र उद्देश्यं कृतं। तथा च तत्रैव तस्यैव निर्देशः प्रथमम् आदौ कृतः। तच्च अग्रे भावस्य निरूपणं कर्तव्यं खलु। अभावस्य निरूपणं किमर्थं क्रियते इति चेत् तत्र भावनिरूपणस्य बहुत्वात् भावपदार्थाः ये सन्ति तेषां निरूपणं बहु अस्ति। अतः वस्तुतः भावस्य निरूपणं कर्तव्यं। तथापि भावपदार्थाः बहवः सन्ति, तेषाम् अवान्तरविभागाः अपि बहवः सन्ति इति कारणेन वस्तुतः अनन्तरम् उद्दिष्टः अस्ति अभावपदार्थः। तस्य आदौ एव प्रभेदनिरूपणं क्रियते। तदेव तत्र श्रीनिवासतीर्थटीकायाम् अस्ति 278 मध्ये आदावेव इति सूचीकटाः न्यायेन इति भावः। सूचीकटाः न्यायेन इति चेत् तत्र एकं तत्र किं भवति, तन्तु भवति, तन्तु भवति सन्नधार। तत्र सूची अपि अस्ति, कटाः अपि अस्ति। सूची नाम सूजे, कटः नाम दोड्डु किं वदामः, कटः इत्यस्य देब्बण इति वयं वदामः। अत्र अत्र भाषायां किम् अस्ति इति अहं जानामि। बृहत् सूची इति चिन्तयामि। तथा च तत्र तन्तोः अन्तःप्रवेशः कुत्र कर्तव्यः इति चेत् तत्र आदौ यद् बहु सूक्ष्ममस्ति अथवा यद् बहु कनीयान् अस्ति तत्र आदौ तन्तोः प्रवेशं कारयित्वा तदनन्तरं यद् बृहदस्ति तत्र तन्तोः अन्तःप्रवेशः क्रियते। तथैव अत्रापि अत्र यत् अल्पमस्ति अभावनिरूपणम् अल्पं स्वल्पमस्ति, भावनिरूपणं तु बहु अस्ति। अतः आदौ अभावनिरूपणं कृत्वा तदनन्तरं भावस्य निरूपणं क्रियते। तथा च तत्र श्लोकः अस्ति पूर्वापरसदात्वेन त्रिविधो भाव इष्यते इति तत्र श्लोकः अस्ति। तत्र पूर्वापरसदात्वेन इत्यत्र अन्ते त्वप्रत्ययः अस्ति। तस्य त्वप्रत्ययस्य सर्वत्र अन्वयः, पूर्व इति पदेनापि अन्वयः, अपर इति पदेनापि अन्वयः, सदा इति पदेनापि अन्वयः। किमर्थं? द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति नियमः अस्ति। अतः द्वन्द्वान्ते श्रूयमाणस्य प्रत्ययस्यापि सर्वत्र सम्बन्धः इति भावेन त्वप्रत्ययस्य सर्वत्र अन्वयः। तथा च तदेव तत्र टीकाकृत्पादे तत्रोक्तं पूर्वत्वेन अपरत्वेन सदात्वेन व्यावर्तकेन धर्मेण त्रिविधः, व्यावर्तकेन त्रिविधः इत्यनेन एतेषां लक्षणान्यपि आह। तथा च तत्र त्रिविधाः अभावाः वर्तन्ते। पूर्वत्वेन अभावः अस्ति, अपरत्वेन अभावः अस्ति, सदात्वेन अभावः अस्ति। तथा च व्यावर्तकेन डिवैडिंग फैक्टर्स अभावेषु व्यावर्तकः धर्मः किं भवति? पूर्वत्वम्, अपरत्वं, सदात्वम् इति व्यावर्तकधर्माः भवन्ति। एतद्रीत्या उक्तम् इति कारणेन अस्य एतेषां त्रिविधानाम् अभावानां लक्षणमपि उक्तम्। तथा च पूर्वाभावः इति अस्ति, तस्य इदानीं
न्याये प्रागभावः इति तस्य शब्दः अस्ति। पूर्वभावः नाम प्रागभावः। तच्च तस्य कः किं लक्षणम् इति चेत् यः अभावः वस्तुत्पत्तेः प्रागेव अस्ति सः पूर्वाभावः। अच्छा, कश्चित् अभावः वस्तुत्पत्तेः पूर्वं वस्तु उत्पन्नः एव नास्ति ततः पूर्वमस्ति, सः अभावः प्रागभावः इत्युच्यते। यथा इदानीम् उदाहरणार्थं घटः इदानीं नोत्पन्नः, अग्रे इदानीम् उत्पद्यते, इदानीमेव अग्रे घटः उत्पद्यते, परन्तु इदानीं नोत्पन्नः। तथा च इदानीं किम् अस्ति? घटप्रागभावः अस्ति। घटः इदानीम् उत्पद्यते किञ्चित् समयानन्तरम्, इदानीं नास्ति, घटः नास्ति। तथा च इदानीं किमस्ति? घटप्रागभावः अस्ति। तथा च वस्तुत्पत्तेः घटोत्पत्तेः प्रागेव अस्ति, प्राक्काले अस्ति, सः भावः किं भवति? घटप्रागभावः भवति। तथा च तस्य लक्षणं यः भावः वस्तुत्पत्तेः प्रागेव अस्ति सः पूर्वाभावः इति प्रागभावस्य लक्षणम्। अत्र दलकृत्यचिन्तनं क्रियते। दलकृत्यचिन्तनं नाम लक्षणे यानि यानि पदानि निविष्टानि तेषां पदानां सार्थक्यचिन्तनं दलकृत्यचिन्तनम् इति भवति। अत्र लक्षणे किं किं प्रविष्टं? यः अभावः वस्तुत्पत्तेः प्रागेव अस्ति सः पूर्वाभावः इति लक्षणम्। अत्र एकैकस्य पदस्य सार्थक्यं भवति। तदिदानीं मन्दारमञ्जर्यां दर्शयन्ति। तत्र वदन्ति 278 मध्ये घटसामग्र्यादौ अतिव्याप्तिवारणाय अभावपदम्। इदानीम् अभाव इति पदं नास्ति इति चिन्तयामः। तस्य लक्षणं किं भवति? यः वस्तुत्पत्तेः प्रागेव अस्ति सः पूर्वभावः इति लक्षणं भवति। यः वस्तुत्पत्तेः प्रागेव अस्ति सः पूर्वभावः। ವಸ್ತುವಿನ ಉತ್ಪತ್ತಿಗಿಂತ ಮುಂಚೆ ಯಾವುದಿದೆಯೋ ಅದು ಪ್ರಾಗಭಾವ ಇತ್ಯೇವ ವದಾಮः चेत् वस्तुत्पत्तेः प्राक् किम् अस्ति? तत्र मृत् अस्ति, दण्डः अस्ति, सापि अस्ति खलु। तत्र घटनिर्माणक्किंत मुञ्चे घटनिर्माणात् प्राक् तत्र किं किम् अस्ति? तत्र दण्डः अपि अस्ति, कुलालः अपि अस्ति। कुलाल ಅಂದ್ರೆ घटनिर्माता कुंबार, तच्च कुलालः अपि अस्ति, मृत् अपि अस्ति, मण्णु इदे, दण्डौ इदे, चक्र इदे। तच्च यः वस्तुत्पत्तेः प्रागेव अस्ति इति वदामः चेत् सः पूर्वभावः इति प्रागभावस्य लक्षणं वदामः चेत् यः नाम मृत् अथवा कुलालः अथवा दण्डः वस्तुत्पत्तेः प्राग् अस्ति, अतः दण्डे अथवा कुलाले अथवा मृदि प्रागभावस्य लक्षणस्य समन्वयः भवति। तथा च अतिव्याप्ति तद्वारणाय तत्र अभावपदं निवेष्यम्। यः वस्तुत्पत्तेः प्रागेव अस्ति नाम तत्र यं कमपि न अभावः एव भवेत्। यः अभावः वस्तुत्पत्तेः प्रागेव अस्ति, यः वस्तुत्पत्तेः प्रागेव अस्ति इति वदामः चेत् तदा दण्ड मृत् कुलालादिषु अतिव्याप्तिः भवति। तद्वारणाय अभाव इति पदम्। यः अभावः वस्तुत्पत्तेः प्रागेव अस्ति, याव अभावो वस्तुविನ उत्पत्तिगिಂತ ಮುಂಚೆ ಇದೆಯೋ ಅದು ಪ್ರಾಗಭಾವ। इदानीं दण्डः वा कुलालः वा चक्रं वा मृत् वा अभावः वा न, तत् भावपदार्थः। अतः दण्डचक्रकुलालादिषु अतिव्याप्तिः न भवति। तत्र वस्तु इति उक्तं। यः अभावः वस्तुत्पत्तेः प्रागेव अस्ति सः पूर्वभावः। वस्तुविनिगिंत ಯಾವ ಅಭಾವವು ವಸ್ತುವಿನ ಉತ್ಪತ್ತಿಗಿಂತ ಮುಂಚೆ ಇದೆಯೋ ಅದು ಪ್ರಾಗ್ಭಾವ ಇತಿ। अत्र वस्तुपदं वस्तुपदेन यं कमपि स्वीकर्तुं शक्नुमः वा? वस्तु ಅಂದ್ರೆ ಬರೀ ಒಂದು ವಸ್ತು, कन्नडे यद् वस्तु अस्ति तथा वस्तुपदेन यं कमपि स्वीकर्तुं शक्नुमः वा? शक्नुमः चेत् किं भवति इति अत्र निरूपणं क्रियते। इदानीं यः अभावः वस्तुत्पत्तेः प्रागेव अस्ति सः पूर्वभावः। अत्र वस्तुत्पत्तेः इत्यत्र वस्तुपदेन कस्य ग्रहणं कर्तव्यं?
यस्य कस्यापि ग्रहणं कर्तुं शक्यते चेत् तदा इदानीं वस्तु नाम अहं किं स्वीकरोमि मृत् इति स्वीकरोमि वस्तुतः किं स्वीकरणीयं यः भावः वस्तुत्पत्तेः घटोत्पत्तेः प्रागेव अस्ति सः घटप्रागभावः घटोत्पत्तेः प्रागेव यः भावः अस्ति सः भावः घटप्रागभावः घटದ ಉತ್ಪತ್ತಿಗಿಂತ ಮುಂಚೆ ಯಾವ ಭಾವ ಇದೆಯೋ ಆ ಘಟದ ಏನ ಭಾವ ಇದೆ ಘಟ ಹುಟ್ಟೋಕ್ಕಿಂತ ಮುಂಚೆ ಘಟದ ಏನ ಭಾವ ಇದೆ ಅದಕ್ಕೆ ಘಟಪ್ರಾಗಭಾವ ಅಂತ ಕರೀತಾರೆ अत्र वस्तुपदेन किं स्वीकृतं तत्र घटस्य स्वीकारः कृतः परन्तु इदानीं वस्तुपदेन यं कमपि स्वीकर्तुं शक्नुमः इति चेत् अत्र इदानीं यः भावः नाम घटप्रागभावः वस्तुत्पत्तेः प्रागेव अस्ति वस्तुत्र घटं न स्वीकरोमि अहं मृत् इति स्वीकरोमि इदानीं मृत् अस्ति घटः नोत्पन्नः घटप्रागभावः अस्ति घटप्रागभावः अस्ति वस्तुत्पत्तेः नाम मृदुत्पत्तेः इति स्वीकरोमि मृत् इद्ರೂ ಕೂಡ ಇನ್ನು ಘಟೋತ್ಪತ್ತಿ ಆಗಿಲ್ಲ ಅಂತಂದ್ರೆ ಘಟಪ್ರಾಗಭಾವ ಇನ್ನು ಹಾಗೆ ಇರುತ್ತೆ ಮಣ್ಣಿದೆ ಘಟ ಇನ್ನೂ ಆಗಿಲ್ಲ ಹಾಗಾದ್ರೆ ಏನಿದೆ ಘಟಪ್ರಾಗಭಾವ ಇನ್ನೂ ಇದೆ ಹಾಗೆ ಎಲ್ಲಿ ತನಕ ಘಟ ಹುಟ್ಟೋದಿಲ್ವೋ ಅಲ್ಲಿ ತನಕ ಘಟಪ್ರಾಗಭಾವ ಇರುತ್ತೆ ಘಟ ಹುಟ್ಟಿದ ತಕ್ಷಣ ಘಟಪ್ರಾಗಭಾವ ನಷ್ಟ ಆಗಿಬಿಡುತ್ತೆ ಅದರಿಂದ ಅದಕ್ಕೆ ಪ್ರಾಕಭಾವ ಘಟ ಹುಟ್ಟೋಕ್ಕಿಂತ ಮುಂಚೆ ಇರುವ ಭಾವ ಅಂತ ಕರೀತಾರೆ घटोत्पत्ते पूर्वं विद्यमानं पूर्वे विद्यमानः अभावः घट उत्पत्ति यदा भवति तदा नष्टं भवति खलु इदं तत्त्वम् इदानीं वस्तुत्पत्तेः नाम यदि अहं वस्तुशब्देन किमपि स्वीकर्तुं शक्नोमि इति भवति चेत् मृत् इति स्वीकरोमि अहं तथा च अत्र यः भावः घटप्रागभावः वस्तुत्पत्तेः प्रागेव अस्ति इति भवेत् वस्तुतः वस्तुत्पत्ति इत्यत्र वस्तुपदेन अहं किं करोमि इदानीं मृत् स्वीकरोमि मृदुत्पत्तेः मृदुत्पत्ति आद मेले इति स्वीकरोमि मृदुत्पत्तेः अनन्तरमपि अस्ति घटप्रागभावः मण्ಣಿದ್ದ ಮೇಲೂ ಕೂಡ ಮಣ್ಣನ್ನು ತಂದು ರಾಶಿ ಹಾಕಿ ಮಣ್ಣ ಹುಟ್ಟಿದ ಮೇಲೂ ಕೂಡ ಮಣ್ಣು ಹುಟ್ಟಿದ ಮೇಲೂ ಅಂದ್ರೆ ಮಣ್ಣನ ನಿರ್ಮಾಣ ಎಲ್ಲ ಆದ್ಮೇಲೂ ಕೂಡ इदानीमपि घटः नोत्पन्न इति कृत्वा घटप्रागभावः अस्ति तत् लक्षणस्य समन्वयः न भवति प्रागभावः असम्भवः नाम किं लक्ष्ये एव लक्षणस्य समन्वयः न भवति चेत् असम्भवः इदानीं लक्ष्यं किं प्रागभावः घटप्रागभावः तत्रैव लक्षणस्य समन्वयः न भवति उदाहरणार्थं यः भावः घटप्रागभावः वस्तुत्पत्तेः मृदुत्पत्तेः प्रागेव अस्ति न मृदुत्पत्तेः अनन्तरमपि अस्ति तथा च असम्भवो दोषः भवति तदर्थं वस्तुशब्देन यस्य कस्यापि ग्रहणं न कर्तव्यं प्रतियोगिनः ग्रहणमेव कर्तव्यं ಯಾವುದೋ ಒಂದು ಪದಾರ್ಥ ಯಾವುದೋ ಒಂದು ವಸ್ತು ತಗೊಳ್ಳೋದಲ್ಲ ಯಾವುದು ಪ್ರತಿಯೋಗಿ ಇದೆಯೋ ಆ ಅಭಾವಕ್ಕೆ ಯಾವುದು ಪ್ರತಿಯೋಗಿಯೋ ಅದನ್ನೇ ತಗೋಬೇಕು तदेव तत्र मन्दारमञ्जर्यामस्ति घटप्रागभावस्य मृदाद्युत्पत्त्यनन्तरमपि सत्त्वेन असम्भवः माभूत् इति प्रतियोगिवाचक वस्तुपदम् वस्तुपदेन कस्य स्वीकारः कर्तव्यः प्रतियोगिनः स्वीकारः एव कर्तव्यः तच्च इदानीं लक्षणसमन्वयः भवति यः भावः प्रागभावः वस्तुत्पत्तेः घटोत्पत्तेः यः भावः घटप्रागभावः वस्तुत्पत्तेः घटोत्पत्तेः प्रागेव अस्ति सः पूर्वाभावः घटप्रागभावः इदानीं वस्तुशब्देन मृतः स्वीकारः न शक्यते किमर्थं मृत् प्रतियोगी नास्ति घटप्रागभावस्य घट एव प्रतियोगी भवति न तु मृत् यस्य भावः उच्यते सः प्रतियोगी अत्र घटस्य प्रागभावः उच्यते इति कारणेन प्रागभावस्य प्रतियोगी भवति घटः न तु मृत् अतः यः भावः घटप्रागभावः वस्तुत्पत्तेः घटोत्पत्तेः प्रागेव अस्ति खलु घटप्रागभावः घटोत्पत्तेः प्रागेव अस्ति अतः सः भावः घटप्रागभावः इत्युच्यते अवगतं खलु अत्र
वस्तुत्पत्तेः इत्यत्र उत्पत्तिपदमस्ति। उत्पत्तिपदम् अत्र किमर्थं निविष्टम् इति चेत् अत्र उत्पत्तिपदम् अत्र अतिव्याप्ति अव्याप्ति असम्भव परिहारार्थं निविष्टम् इति न। वस्तुतः लक्षणे यं कमपि पदं वयं निवेशयामः चेत् तत् पदम् अतिव्याप्तिं वा अव्याप्तिं वा असम्भवं वा वारयेत्। विना प्रयोजनं लक्षणे यस्य कस्यापि पदस्य निवेशः न कर्तव्यः। यदि वयं लक्षणे यं कमपि पदं निवेशयामः चेत् तत्र तस्य पदस्य सार्थकता नाम अतिव्याप्तिपरिहारो वा अव्याप्तिपरिहारो वा असम्भवपरिहारो वा भवेत्। परन्तु अत्र उत्पत्ति इति पदेन कस्य परिहारः भवति? अतिव्याप्तेः वा अव्याप्तेः वा असम्भवस्य वा कस्य परिहारः भवति इति चेत् तत्र उच्यते उत्पत्तिपदं तु प्रागभावस्य उत्पत्तिपर्यन्तम् अनुवृत्तिः न तु ततः प्राङ् निवृत्तिः इति दर्शयितुं, न तु लक्षणान्तर्गतम्। अत्र उत्पत्तिपदं लक्षणे प्रविष्टं नास्ति। तथा च किमर्थं तत्र उत्पत्तिपदं निविष्टम् इति चेत् एकं तत्त्वं सूचयितुं तावदेव। किं तत्त्वम् इति चेत् अत्र प्रागभावः यः अस्ति तत्तु किं भवति? पदार्थस्य प्रतियोगी यदस्ति पदार्थः यः प्रतियोगी पदार्थः अस्ति तस्य उत्पत्तिपर्यन्तमेव भवति तत्। इदानीं घटप्रागभावः अस्ति चेत् सः प्रागभावः कियत्पर्यन्तं भवति चेत् घटोत्पत्तिपर्यन्तमेव भवति। तदनन्तरं तस्य प्रागभावस्य निवृत्तिः भवति, तन्नष्टं भवति इति सूचयितुं स च अयं प्रागभावः उत्पत्तिपर्यन्तमेव तिष्ठते, तदनन्तरं घटोत्पत्त्यनन्तरं नश्यति इति सूचयितुं तत्र उत्पत्तिपदं निविष्टं, न तु तत् लक्षणान्तर्गतम्। तथा च इदानीं किं भवति? घटस्य उत्पत्तेः पूर्वं विद्यमानः घटोत्पत्त्यनन्तरम् अविद्यमानः अभावः भवति प्रागभावः। तथा च एतादृशरीत्या विद्यमानः अभावः एक एव, स एव प्रागभावः एव, अन्यः कश्चन अभावः न भवति इति प्रागभावस्य लक्षणं। तथा च यः अभावः वस्तुत्पत्तेः प्रागेव अस्ति सः पूर्वाभावः। यस्तु वस्तुध्वंसात् परतः एव अस्ति सः अपराभावः। यः अभावः वस्तुध्वंसानन्तरम् एव भवति सः अपराभावः। तस्य ध्वंस इति नाम, अपराभावः इत्यत्र अस्ति, तस्य ध्वंस इति इदानीं नैयायिकाः कथयन्ति। अच्छा, इदानीं घटः अस्ति, कश्चन आगच्छति मुद्गरं दोन्ने मुद्गरं स्वीकृत्य घटं नाशयति। तथा च किमभूत्? घटोत्पत्त्यनन्तरमेव तस्य इदानीम् अभावः अस्ति। तथा च तस्य अभावस्य किं नाम? अपराभावः। घटः आसीत्, कश्चन आगतवान्, मुद्गरं स्वीकृतवान्, घटं नाशितवान्, इदानीं किमस्ति? घटध्वंसः अस्ति। तथा अस्य भावस्य ध्वंस इति नाम, अथवा अपराभावः इति नाम। यस्तु वस्तुप्रध्वंसात् परत एव, वस्तुध्वंसस्य अनन्तरमेव यः अभावः भवति तस्य अभावस्य अपराभावः इति नाम, तस्य इदानीं ध्वंस इति संज्ञा वर्तते। यस्तु सदा अस्ति, यः अभावः सर्वदा भवति तस्य अभावस्य सदाभावः इति नाम। इदानीं प्रकृते नैयायिकाः तस्यैव अत्यन्ताभावः इति शब्देन व्यवहारं कुर्वन्ति। इत्थं प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः इति भेदेन त्रिविधः अभावः विद्यन्ते। अहं तत्र दलकृत्यादिचिन्तनम् अपि भवतां भवतु इति धिया तत्र आदिमस्य प्रागभावलक्षणस्य दलकृत्यं तत्र मन्दारमञ्जर्यां यथोक्तं तथा निरूपितवान्। क्लेशः भवति चेत् अनुवादे अहं साहाय्यं करोमि। अस्तु तर्हि।
पाठस्य समाप्तिं कुर्मः। हरे नमः। नमस्कार आचार्य। हरे नमः। हरे नमः।